श्रीं क्लीं ऐं मरं मं मं हं सं तं पं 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 मं मं हं हं सं सं तं तं पं पं छं छं छीं छीं श्रीं श्रीं ह्रां ह्रां ह्रीं ह्रीं द्रवितवे नमो हृदे भगवते श्रीमते ॐ ह्रीं क्रां मम पापं खण्डे खण्डे जय जय दह दह पच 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 ॐ नमो अरं झं ज्रीं श्रीं हं सं जं वं र य स क्षां क्षीं क्षुं क्षं शं शं श्वं शं श श्रीं ह्रां ह्रीं ह्रूं ह्रं ह्रैं ह्रूं ह्रौं ह्रं रः ह्रां ह्रीं क्रां नवे नमो ते भगवते श्रीमते ठ ठ अस्माकं श्रीरस्तु रतिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। एवमस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवतनाथ परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्री शांति भट्टारक पाद पद्म प्रसाद सत्यं शिवैरागेश्वरी अभिवृद्धिरस्तु सतां सशिष्य शिष्यवृन्दापस्तन्तु नः। ॐ प्रश्वादय शिवदिवान् चतुर्विंशति अर्हन्तु भगवन्तः सर्वज्ञः परमङ्गलं देह अस्माकम् इहामुत्र च सिद्धिं तन्वन्तु सत्यं कार्येषु इहामुत्र च सिद्धिं पृच्छन्तु नः। ॐ नमो रते भगवते श्रीमते श्रीमत्पार्श्वतीर्थङ्कराय श्रीमद्दत्ते रूपाय निबते चुमते प्रभामण्डलमण्डिताय द्वादशकण्ठसहिताय अष्टसहिताय समर्षण केवलज्ञानलक्ष्मीशोभिताय अष्टादशदोषरहिताय शिशुवाणी संयुक्ताय परमेष्टि पवित्राय सम्यक् स्वयंभुवे सिद्धाय पिताय परमात्मने परम सुखाय त्रैलोक्यमहिताय अनंत संसार चक्रपरिवर्तनाय अनंत ज्ञान दर्शन वीर सुखासत्पदाय त्रैलोक्यवशंकराय सत्यज्ञानाय सत्यब्रह्मणे बृहत्फणामण्डलमण्डिताय ऋषिहारिका शावक प्रमुख चतुसंगम सर्वनाशनाय ख्यातिकरं शङ्कराय अचलाय अभवाय अस्माकं श्री श्रीमन् मयंक जैनची सुंदरनिवासना सपरिवार एवं श्री श्रीमन् गौरव जैनची रजनी वेणु जैनची सुंदरनिवासना सपरिवार एवं श्री श्रीमन् रविकांत जैनची विजयजी मयंक जी एवं अभय नारायण संयुक्त परिवार से एवं श्री श्रीमन् अशोक कुमार जैन जी एडवोकेट श्रीमती मीना जी अंगनिवासना सपरिवार एवं श्री श्रीमन् प्रफुल्ल कुमार जैन जी श्रीमती उषा जी राजन जी इंदौर सपरिवार एवं अभय नारायण संयुक्त परिवार से एवं ज्ञानदान गुरुकुल के समस्त छात्र छात्राएं व्याधिं घिनन्तु व्याधिं घिनन्तु व्याधिं घिनन्तु। शुचिताभिषेक पूजन प्रसाद अस्माकं सेवकानां सर्वदोष शोक पीडाविनाशनं भवतु। ॐ नमो हृदय भगवते कृष्णशान्तिपते चमूर्तये नमः। श्री शान्तिनाथाय शान्तिकराय सर्वविघ्नविनाशनाय सर्वरोगमुक्तिविनाशनाय सर्वपर्कचिदोपद्रवविनाशनाय सर्वकार्यशान्तिकराय ॐ ह्रां ह्रीं ह्रूं ह्रौं नमः मम सर्वविघ्नं शान्तिं कुरु कुरु मम सर्वदुष्टं कुरु कुरु मम सर्वकष्टं कुरु कुरु स्वाहा। मम कामं छिन्न छिन्न भिन्न भिन्न रतिकामं बलिकामं क्रोधं पापं भैरं च भयं सर्वशत्रुविघ्नं सर्वविघ्नं सर्वराज्यं सर्वग्रहभयं सर्वदोषं व्याधिं च सर्वपरमन्त्रं सर्वात्मनाथं च सर्वशत्रुमुक्षिरोगमक्षिरोगं फलमारिं अश्वमारिं सर्वकुर्वेदार शाकटाकिनी भयानि सर्ववेदनीयं अस्माकम् अशुभकरं जने दुःखानि दुष्टजनकदान मन्दकन्ददर्शनदोषान् सर्वदुष्टदेवदान विनाशिनी सर्वाष्कुलीनाचनि सर्वसार्वजनं रक्षक सर्पाधिकृतोषान् सर्वसिंहास्पदाधिकृतोषान् पशुमानचटनिर्देशं मोहवशीकरणाधिकृतोषान्। ॐ ह्रीं अस्मयं चक्रविक्रम सततेजवर्षारवीरशान्ति पुरे पुरे सर्वजीवानन्दनं सर्वजनानन्दनं सर्वव्यानन्दनं सर्वगोकुलानन्दनं च सर्वराजानन्दनं सर्वग्रामनगर खेट कर्मठ पटं पटं सम्भानन्दनं सर्वानन्दनं कुरु कुरु स्वाहा। यत् सुखं दशलोकेषु व्याधिः सर्वार्जितम् अभयं श्रीं आरोग्यं स्वस्तिरस्तु विधीयते श्री शान्तिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु अस्माकं तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुलवर्धनानि सदा सन्तु सततं शिवाय अभिवृद्धिरस्तु। ॐ ह्रीं श्रीं क्लीं ऐं वरमस्योसनाभिधेन वरीकाणं ह्रौं सर्वशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं वरमस्योसनाभिधेन वरीकाणं ह्रौं सर्वशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं वरमस्योसनाभिधेन वरीकाणं ह्रौं सर्वशान्तिं कुरु कुरु स्वाहा। आयुर्बलिविलासं सकलसुखललित्वादुनाल्पङ्क्तिनं वीरं शरीरं रूपमनुचकीर्तिं सिद्धिवृद्धिं समृद्धिं प्रदत्तानसुखचैवतापं कान्तिं शान्तिं समाधिं जगन्महाशान्तिधारा शान्तिधारा शान्तिधारा समुचितानां प्रतिपालकानां यतीन्द्र सामान्यतपूर्णां देशस्य राष्ट्रस्य वरस्य राज्ञः करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र। जय बोलो शांतिनाथ भगवान। इसको कुछ नहीं मिलेगा, सबको बादाम। मुनिसुव्रतनाथ भगवान की जय। पार्श्वनाथ भगवान की।